जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। सर्गः 3 श्लोका नंबर 11। रौञ्चबर्हिणसङ्घुष्टैः राजहंसनिषेवितैः सूर्याभरणनिर्घोषैः सर्वतः परिनादिताम् वस्वोकसारप्रतिमां समीक्ष्य नगरीं ततः खमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः। तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम् अनुत्तमामृद्धिमतीं चिन्तयामास वीर्यवान्। नेयमन्येन नगरी शक्त्या धर्षयितुं बलात् रक्षिता रावणबलैरुद्यतायुधपाणिभिः। कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद् भूमिर्मैन्दद्विविधयोरपि। विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य कपिमुख्यस्य मम चैव गतिर्भवेत्। समीक्ष्य च महाबाहो राघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः। तां रत्नवसनोपेतां गोष्ठागारावतंसिकां यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषिताम्। तां नष्टतिमिरां दीपैर्भास्वरैश्च महाग्रहैः नगरीं राक्षसेन्द्रस्य सददर्श महाकपिः। अथ सा हरिशार्दूलं प्रविशन्तं महाकपिं नगरी स्वेन रूपेण ददर्श पवनात्मजम्। सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना। पुरस्तात्तस्य वीरस्य वायुसूणोरतिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजम्। कस्त्वं केन च कार्येण इह प्राप्तो वनालय कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते। न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्त समन्ततः। अथ तामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि तत्तत्त्वं यन्मां त्वं परिपृच्छसे। का त्वं विरूपणयना पुरद्वारेव तिष्ठसे किमर्थं चापि मां क्रोधान् निर्भर्त्सयसि दारुणे। हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम्। अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमाम्। न शक्यं मामवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्तस्त्वप्स्यसे निहतो मया। अहं हि नगरी लङ्का स्वयमेव प्लवङ्गम सर्वतः
परिरक्षामि अतस्ते कथितं मया। लङ्काया वचनं श्रुत्वा हनूमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितशैल इवापरः। स तां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाषेऽथ मेधावी सत्त्ववान् प्लवगर्षभः। द्रक्ष्यामि नगरीं लङ्कां साटप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे। वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे। तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरम्। मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता न शक्यं हृद्यते द्रष्टुं पुरीयं वानराधम। ततः स हरिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतम्। ततः कृत्वा महानादं सा वै लङ्का भयङ्करं तलेन वानरश्रेष्ठं ताडयामास वेगिता। ततः स हरिशार्दूलो लङ्कया ताडितो भृशं ननादसुमहानादं वीर्यवान् मारुतात्मजः। ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजघानैनां हनुमान् क्रोधमूर्च्छितः। स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी। पपात सहसा भूमौ विकृताननदर्शना। ततस्तु हनुमान् वीरस्तां दृष्ट्वा विनिपातिताम् कृपाञ्चकार तेजस्वी मन्यमानस्त्रियं च ताम्। ततो वै भृशमुद्विग्ना लङ्का सा गद्गदाक्षरम् उवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमम्। प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः। अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम निर्जिताहं त्वया वीर विक्रमेण महाबल। इदं च तथ्यं शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयं स्वयंभुवा दत्तं वरदानं यथा मम। यदा त्वां वानरः कश्चिद् विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतम्। स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयंभूविहितः सत्यो न तस्यास्ति व्यतिक्रमः। सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसाञ्चैव सर्वेषां विनाशः समुपागतः। तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां
विधत्स्व सर्वकार्याणि यानि यानिह वाञ्छसि प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।